Namo Venkateshaya. Today is a special day in our Suprabhatam journey. In this episode, I'll be chanting the first 15 shlokas of the Sri Venkatesha Suprabhatam one after another, invoking the divine morning of Lord Venkatesha. Let's chant together with love and devotion. Settle in, close your eyes, and allow each verse to gently awaken your spirit. Shall we begin? ॐ कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम् कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु मातः समस्तजगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम् मातः समस्तजगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे अत्र्यादिसप्तर्षयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम् पञ्चाननाब्जभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम् ईषत्प्रफुल्लसरसीरुहनारिकेलपूकद्रुमादिसुमनोहर पालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम् उन्मील्य नेत्रयुगमुत्तमपञ्जरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा शलीलमतकेलिशुकः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम् तन्त्री प्रकर्षमधुरास्वनया विपञ्च्या गायन्त्यनन्तचरितं तव नारदोऽपि भाषा समग्रमसत्कृतचारुरम्यं शेषाद्रिशेखरविभो तव सुप्रभातम् भृङ्गावली च मकरन्दरसानुवित्तजङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्त्यसरसीकमलोद्धरेभ्यः शेषाद्रिशेखरविभो तव सुप्रभातम् योषागणेन वरदध्निविमर्थ्यमाने घोषालयेषु दधिमन्तनतीव्रघोषः रोषत्कलिं वितततेककुभश्च कुम्भाः शेषाद्रिशेखरविभो तव सुप्रभातम् पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कवलयस्य निजाङ्गलक्ष्म्याः भैरीनिनादमिव बिभ्रति तीव्रनादं शेषाद्रिशेखरविभो तव सुप्रभातम् श्रीमन्नभीष्टवरदाखिल लोकबन्धो श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्
श्रीमन्नभीष्टवरदाखिल लोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्चि सनन्तनाद्याः द्वारे वसन्ति वरनेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रि नारायणाद्रिवृषभाद्रिवृषाद्रिमुख्यम् आख्यात्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। Thank you for chanting with me. Each of these 15 shlokas is a gentle offering, inviting peace, devotion, and divine grace into our mornings. We'll continue this journey slowly and mindfully, one verse at a time in the upcoming episodes. Until then, hold this vibration close to your heart and keep chanting. Om Namo Venkateshaya. See you in the next episode.